अथैकोनचत्वारिंशः सर्गः मणिम् दत्त्वा ततः सीता हनूमन्तमथाब्रवीत् अभिज्ञानमभिज्ञातमेतद्रामस्य तत्त्वतः मणिम् दृष्ट्वा तु रामो वै त्रयाणाम् संस्मरिष्यति वीरो जनन्या मम च राज्ञो दशरथस्य च स भूयस्त्वम् समुत्साह चोदितो हरिसत्तमा अस्मिन् कार्यसमुत्साहे प्रचिन्तय यदुत्तरम् त्वमस्मिन् कार्यनिर्योगे प्रमाणम् हरिसत्तमा तस्य चिन्तय यो यत्नो दुःखक्षयकरो भवेत् हनूमन्यत्नमास्थाय दुःखक्षयकरो भव स तथेति प्रतिज्ञाय मारुतिर्भीमविक्रमः शिरसा वन्द्य वैदेहीम् गमनायोपचक्रमे ज्ञात्वा सम्प्रस्थितम् देवी वानरम् पवनात्मजम् बाष्पगद्गदया वाचा मैथिलीवाक्यमब्रवीत् हनूमन्कुशलम् ब्रूयाः सहितौ रामलक्ष्मणौ सुग्रीवम् च सहामात्यम् सर्वान् वृद्धांश्च वानरान् ब्रूयास्त्वम् वानरश्रेष्ठकुशलम् धर्मसंहितम् यथा च स महाबाहुर्माम् तारयति राघवः अस्माद्दुःखाम्बुसंरोधात् त्वम् समाधातुमर्हसि जीवन्तीम् माम् यथा रामः सम्भावयति कीर्तिमान् तत्त्वया हनुमन्वाच्यम् वाचा धर्ममवाप्नुहि नित्यमुत्साहयुक्तस्य वाचः श्रुत्वा मयेरिताः वर्धिष्यते दाशरथेः पौरुषम् मदवाप्तये मत्सन्देशयुता वाचस्त्वत्तः श्रुत्वैव राघवः पराक्रमे मतिम् वीरो विधिवत्संविधास्यति सीतायास्तद्वचः श्रुत्वा हनूमान्मारुतात्मजः शिरस्यञ्जलिमाधाय वाक्यमुत्तरमब्रवीत् क्षिप्रमेष्यति काकुत्स्थो हरिर्क्षप्रवरैर्वृतः यस्ते युधि विजित्यारीन् शोकम् व्यपनयिष्यति न हि पश्यामि मर्त्येषु नासुरेषु सुरेषु वा यस्तस्य वमतो बाणान् स्थातुमुत्सहते ग्रतः अप्यर्कमपि पर्जन्यमपि वैवस्वतम् यमम् स हि सोढुम् रणे शक्तस्तव हेतोर्विशेषतः स हि सागरपर्यन्ताम् महीम् साधितुमर्हति त्वन्निमित्तो हि रामस्य जयो जनकनन्दिनी तस्य तद्वचनम् श्रुत्वा सम्यक् सत्यम् सुभाषितम् जानकी बहु मे नेतम् वचनम् चेदमब्रवीत् ततस्तम् प्रस्थितम् सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितम् वाक्यम् सौहार्दादनुमानयत् यदि वा मन्यसे वीरवसैकाहमरिन्दम कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि मम चैवाल्पभाग्यायाः सान्निध्यात्तव वानरा अस्य शोकस्य महतो मुहूर्तम् मोक्षणम् भवेत् ततो हि हरिशार्दूल पुनरागमनायतु प्राणानामपि सन्देहो मम स्यान्नात्र संशयः तव दर्शनजः शोको भूयो माम् परितापयेत् दुःखादुःखपरामृष्टाम् दीपयन्निव वानरा अयम् च वीरसन्देहस्तिष्ठतीव ममाग्रतः सुमहांस्त्वत्सहायेषु हर्यर्क्षेषु हरीश्वरा कथम् नु खलु दुष्पारम् तरिष्यन्ति महोदधिम् तानि हरीर्क्षसैन्यानि तौ वानरवरात्मजौ त्रयाणामेव भूतानाम् सागरस्येह लङ्घने शक्ति स्याद्वैनते यस्य तव वा मारुतस्य वा तदस्मिन् कार्यनिर्योगे वीरैवम् दुरतिक्रमे किम् पश्यसे समाधानम् तम् हि कार्यविदाम्बरः काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्नयशस्यस्ते फलोदयः बलैः समग्रैर्युधि माम् रावणम् जित्य संयुगे विजयीस्व पुरम् यायात् तत्तस्य सदृशम् भवेत् बलैस्तु सङ्कुलाम् कृत्वा लङ्काम् परबलार्दनः माम् नयेद्यदि काकुत्स्थस्तत्तस्य सदृशम् भवेत् तद्यथा तस्य विक्रान्तमनुरूपम् महात्मनः
भवेदाहवशूरस्य तथा त्वमुपपादया तदर्थोपहितं वाक्यं प्रश्रितं हेतुसंहितं विशम्य हनुमान् शेषं वाक्यमुत्तरमब्रवीत् देवि हरियर्क्षसैन्यानामीश्वरः प्लवताम्बरः सुग्रीवः सत्यसम्पन्नस्तवार्थे कृतनिश्चयः स वानरसहस्राणाम् कोटीभिरभिसंवृतः क्षिप्रमेष्यति वैदेहि राक्षसानाम् निबर्हणः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनःसङ्कल्पसम्पाता निदेशे हरयस्थिताः येषाम् नोपरिनाधस्तान्न तिर्यक् सज्जते गतिः न च कर्मसु सीदन्ति महत्स्वमित तेजसः असकृत्तैर्महोत्साहैः ससागरधराधरा प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तः प्रत्यवरः कश्चिन्नास्ति सुग्रीवसन्निधौ अहम् तावदिह प्राप्तः किम् पुनस्ते महाबलाः न हि प्रकृष्टाः प्रेष्यन्ते हीतरे जनाः तदलम् परितापेन देवि शोको व्यपैतु ते एकोत्पातेन ते लङ्कामेष्यन्ति हरियूथपाः मम पृष्ठगतौ तौ च चन्द्रसूर्या विवोदितौ त्वत्सकाशम् महासङ्घौ नृसिंहावागमिष्यतः तौ हि वीरौ नरवरौ सहितौ रामलक्ष्मणौ आगम्य नगरीम् लङ्काम् सायकैर्विधमिष्यतः सगणम् रावणम् हत्वा राघवो रघुनन्दनः त्वामादाय वरारोहे स्वपुरीम् प्रतियास्यति तदाश्वसि हि भद्रम् ते भवत्वम् कालकाङ्क्षिणी न चिराद्रक्ष्यसे रामम् प्रज्वलम् तमिवानलम् निहते राक्षसेन्द्रे च सपुत्रामात्यबान्धवे त्वम् समेष्यसि रामेण शशाङ्केनेव रोहिणी क्षिप्रम् त्वम् देवि शोकस्य पारम् द्रक्ष्यसि मैथिली रावणम् चैव रामेण द्रक्ष्यसे निहतम् बलात् एवमाश्वास्य वैदेहीम् हनूमान् मारुतात्मजः गमनाय मतिम् कृत्वा वैदेहीम् पुनरब्रवीत् तमरिघ्नम् कृतात्मानम् क्षिप्रम् द्रक्ष्यसि राघवम् लक्ष्मणम् च धनुष्पाणिम् लङ्काद्वारमुपागतम् नखदंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रम् द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानाम् लङ्कामलयसानुषु नर्दतान् कपिमुख्यानामार्ये यूथान्यनेकशः स तु मर्मणि घोरेण ताडितो मन्मथेषुणा न शर्म लभते रामः सिंहार्दित इव द्विपः रुदमादेवि शोकेन मा भूत्ते मनसोभयम् शचीव भर्त्रा शक्रेण सङ्गमेष्यसि शोभने रामाद्विशिष्टः कोऽन्योऽस्ति कश्चित् सौमित्रिणा समः अग्न्यमारुतकल्पौ तौ भ्रातरौ तव संश्रयौ नास्मिंश्चिरम् वत्स्यसि देवि देशे रक्षोगणैरध्युषिते तिरौद्रे न ते चिरादागमनम् प्रियस्य क्षमस्व मत्सङ्गमकालमात्रम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे एकोनचत्वारिंशः सर्गः